नमः सर्वेभ्यः। भाषापाकः तृतीयः इत्यस्य अद्य षष्ठः पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सुबन्तप्रकरणस्य अध्ययनम् इदानीं प्रचलत् अस्ति। पूर्वस्मिन् वर्गे 224 इति यावत् अस्माभिः पाठाः अधीताः। अद्य अग्रे सरामः। अग्रे विद्यमानाः केचन पाठाः अतिक्लिष्टाः सन्ति, अतः किञ्चित् ध्यानं दत्त्वा श्रूयताम्. So today's class involves a lot of Shastra aspects, lot of complicated arguments and counter arguments. So please pay close attention. भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः पञ्चविंशत्यधिकद्विशततमः पाठः परम्परा इति शब्दस्य व्युत्पत्तेः विषये चर्चां करोति। तत्र परम्परा इति शब्दस्य कः अर्थः इति चेत् lineage, progeny, an uninterrupted convention across the generations इति आशयः। अस्मिन्नेव अर्थे अयं शब्दः साहित्ये अपि बहुत्र प्रयुक्तः दृश्यते। कुमारसम्भवे रेजे मुनिपरम्परा, द lineage of मुनीस्। भगवद्गीतायाम् एवं परम्परा प्राप्तं तथा राजर्षयो विदुः इति अस्ति। कादम्बर्याम् अनर्थपरम्परा इति अपि प्रयोगः दृश्यते। अनेन प्रकारेण बहुषु स्थलेषु दृश्यमानः अयं परम्परा इति शब्दः कथं सिद्ध्यति इत्यस्मिन् विषये काचित् शास्त्रचर्चा अत्र अस्मिन् पाठे कृता वर्तते। तत्र आदौ अष्टाध्याय्यां पञ्चमाध्यायस्य द्वितीयपादस्य दशमं सूत्रं परोवर परम्पर पुत्रपौत्रमनुभवति इत्यस्मिन् सूत्रे पाणिनिना परम्पर इति अकारान्तः शब्दः प्रयुक्तः अस्ति। आकारान्तः शब्दः कुत्रापि न दृश्यते, परन्तु अकारान्तः शब्दः अस्ति। अयं शब्दः अत्र अस्मिन् सूत्रे कथं सिद्ध्यति इति चेत् पर इति एकः शब्दः, परतर इति अपरः शब्दः. So para is something that is beyond our immediate understanding. Paratara is something even beyond that. अनेन प्रकारेण पर तथा परतर उभयोः अनुभवं प्राप्नोति. Somebody who experiences beyond and even beyond than that. अस्मिन् अर्थे पर प्लस परतर इत्यत्र ख इति प्रत्ययः भवति. अस्य प्रत्ययस्य उपस्थितौ परतर इति शब्दस्य पर इति आदेशः भवति. मध्ये कश्चन मकारः आगच्छति. अनन्तरं प्रक्रियां कृत्वा परम्परीण इति शब्दः सिद्ध्यति. एतत् सर्वम् अस्मिन् सूत्रे उक्तमस्ति. इत्युक्ते किम्? मूलरूपेण पर तथा परतर इति द्वौ शब्दौ तत्र ख इति प्रत्ययः यदा क्रियते तदा प्रक्रियायां परम्पर इति कश्चन शब्दः एकस्मिन् सोपाने निर्मितः, सिद्धः, प्राप्तः दृश्यते. So parampara is not a standalone word that is being used in this sutram. अस्मिन् सूत्रे निर्दिष्टः परम्पर इति शब्दः वस्तुतः पर तथा परतर एतयोः मेलनं कृत्वा ख प्रत्ययः तत्र अस्ति चेदेव प्रक्रियायाम् एकस्मिन् सोपाने सिद्ध्यति. So a word which has been generated as a part of a step in a prakriya
तस्मात् शब्दात् परंपरा इत्यस्य व्युत्पत्तिः प्रायेण न संभवति. If parampara would have been a standalone word, तत्र परंपरा इति भवेत्, परन्तु अत्र तादृशं नास्ति. परंपर इति शब्दः प्रक्रियायाम् एकस्मिन् सोपाने निर्मीयते, सिद्ध्यति. अतः तत्र अस्मात् शब्दात् परंपरा इति शब्दः नैव भवेत्. किमर्थं? परंपर इति परिवर्तनं ख प्रत्ययस्य उपस्थितौ एव भवति. परंपरिण इति शब्दस्य सिद्धौ एव सोपानरूपेण विद्यते. तत्र विद्यमानः परंपर इति शब्दः पृथग् रूपेण प्रयोगं न अर्हति. अतः तस्मात् परंपरा इति शब्दः नैव सिद्ध्यति. अमरकोशस्य किञ्चित् अध्ययनं कुर्मश्चेत् तत्र अमरकोशे अपि परंपरा इति शब्दः नैव दत्तः दृश्यते. परन्तु परंपरा इत्यस्मात् प्राप्तः पारंपर्य इति कश्चन शब्दः अमरकोशे दत्तः अस्ति. पारंपर्य उपदेशे स्याद् ऐतिह्यम् इतिहाव्ययम् इति तत्र कश्चन श्लोकस्य अंशः वर्तते. तत्र उपदेश इत्यस्य विशेषणरूपेण पारंपर्य इति शब्दः प्रयुक्तः दृश्यते. कीदृशः उपदेशः? पारंपर्यः उपदेशः. किं नाम पारंपर्यः? परंपरया प्राप्तः, the one that has been obtained by the generations. So परंपरया आगतः इत्यस्मिन् अर्थे ततः आगतः इति सूत्रेण अण तदनन्तरं शय इति प्रत्ययं कृत्वा पारंपर्य इति शब्दः सिद्ध्यति. तादृशः उपदेशः पारंपर्य उपदेशः इति तत्र प्रयोगः दृश्यते. अतः परंपरा इति शब्दः अवश्यम् अस्ति. पूर्वं साहित्ये परंपरा, जनरेशन्स्, लीनियेज् इत्यस्मिन् अर्थे यः कोऽपि प्रयुक्तः दृष्टः सः दोषपूर्णः न. परंपरा इति शब्दः अवश्यम् अस्ति, परन्तु तत्र अष्टाध्याय्यां सूत्ररूपेण तस्य सरलतया व्युत्पत्तिः न दृश्यते. अमरकोशे अपि सः शब्दः पृथक्तया न दत्तः अस्ति. तर्हि परंपरा इति शब्दः कथं साधनीयः? हाउ टू डिराइव द वर्ड परंपरा इति प्रश्ने कृते तत्र रयमुकुटः इति अमरकोशस्य कश्चन व्याख्याता, तेन एका व्युत्पत्तिः तत्र दत्ता वर्तते. So he wrote the commentary on Amarakosha in 14th century. He gave a certain vyutpatti for the word parampara, from which this paramparya has been derived. अतः अत्र रयमुकुटस्य मतेन परंपरा इति शब्दः कथं सिद्ध्यति इति चेत् सः किं वदति? परंपरा मीन्स कमिंग फ्रॉम जनरेशन्स. अतः तत्र पूर्व is the immediate parents or one generation before, and purvatara, the generations even before that. अनेन प्रकारेण पूर्व प्लस पूर्वतर इति समासं कृत्वा तत्र ख प्रत्ययः नास्ति चेदपि द्वयोः शब्दयोः पर इति आदेशः भवति. So purva gets converted to para, purvatara also gets converted to para, and a ma is inserted. अनेन प्रकारेण परंपर इति अकारान्त शब्दः तदनन्तरं टाप् प्रत्यये कृते परंपरा इति आकारान्त शब्दः सिद्ध्यति. अतः अत्र अग्रे अत्र सुधाव्याख्याने किमुच्यते? मुकुटेन उक्तं, रयमुकुटः इति अमरकोशस्य व्याख्याता, तेन किमुक्तं? पूर्वे च पूर्वतराश्च इति द्वन्द्वसमासे कृते. सो पूर्व एंड पूर्वतर एतयोः द्वन्द्वसमासे कृते तत्र परोवर परंपर पुत्र पौत्रम् अनुभवति इति सूत्रे परंपर इति शब्दः अस्ति. तस्य सामर्थ्यादेव कथंचित् पूर्व प्लस पूर्वतर बिकम्स परंपर.
So there is no sutra, there is no logic, nothing. Purva plus purvatara becomes parampara, magic. इति तत्र रयमुकुटस्य मतमस्ति. तत्र सः कथं पुष्टिं करोति? How does he justify his argument? He says पाणिनिना परोवर परम्पर इत्यत्र परम्पर इति शब्दः प्रयुक्तः अस्ति. अतः अयं शब्दः भाषायाम् अवश्यं विद्यते. सूत्रे अयं शब्दः प्रयुक्तः अस्ति. अस्य कः अर्थः इति चेत् अयं शब्दः भाषायां विद्यते. अतः अस्य विधानसामर्थ्यादेव परम्पर इति शब्दः अवश्यं भवितुम् अर्हति. तस्य सिद्धिः कथं भवति इति चेत् पूर्व प्लस पूर्वतर गिव्स परम्पर इति तत्र मुकुटस्य आशयः. इदानीं परोवर परम्पर इति सूत्रे यथा अस्माभिः पूर्वमेव दृष्टं ख प्रत्ययस्य उपस्थितौ एव एतादृशं परिवर्तनम् अनुमन्यते. Only when there is a kha pratyaya that parampara can actually be created. तादृशः ख प्रत्ययः अत्र नास्ति चेदपि न दोषः इति तत्र रयमुकुटस्य मतम्. अतः सः अग्रे किं स्पष्टीकरोति? विनापि प्रत्ययं परम्परा शब्दः दृश्यते. सो विदाउट द ख प्रत्यय तत्रापि परम्परा इति शब्दः अवश्यं भवितुम् अर्हति इति तस्य आशयः. यद्यपि पाणिनिना ख प्रत्ययस्य उपस्थितौ एव तत्र परम्पर इति शब्दः सूत्रे दत्तः अस्ति, तथापि सूत्रे विधानसामर्थ्यात् तादृशः पृथग् रूपेण शब्दः भिन्नः वर्तते. तत्र ख प्रत्ययस्य अपि आवश्यकता नास्ति इति सर्वं तत्र रयमुकुटेन निर्दिष्टमस्ति. एतद् सर्वमपि अनुचितम् इति अत्र अमरकोशस्य सुधा व्याख्याने स्पष्टीक्रियते. So Sudha Vyakhya is another Vyakhya of Amarakosha. Rayamukutta wrote his own Vyakhya in 14th century. Sudha Vyakhya is in 16th century. It is written by Bhanuji Dikshita, the son of Bhattoji Dikshita. So 200 years later. So in this commentary, he refers to another commentary on the Amarakosha by Rayamukutta, and many places he will accept what Rayamukutta has said. Many places he will object what Rayamukutta has said. अनेन प्रकारेण अत्र रयमुकुटेन यत् किमपि उक्तमस्ति तत् सम्यक् नास्ति इति अत्र सुधा व्याख्यायां स्पष्टीकृतमस्ति. इदानीं किमर्थम् एतद् अनुचितमस्ति, किमर्थम् एतद् चिन्त्यम् अस्ति? सः किं वदति? सम्पूर्णं वाक्यं पश्यामः. यत्तु whatever मुकुटेन उक्तम् पूर्वे च पूर्वतराश्च इति द्वन्द्वे परोवर परम्पर पुत्र पौत्रम् अनुभवति इति निर्देशात् परम्पर इति आदेशः तत्र टापि परम्परा तत्र विनापि प्रत्ययं परम्परा शब्दः भवितुम् अर्हति. एतत् सर्वं यत् किमपि तेन उक्तं तच्चिन्त्यम्. किमर्थं चिन्त्यम् इति चेत् तत्र सुधा व्याख्याने भानुजी दीक्षितेन अयं पक्षः उपस्थापितः वर्तते यत् परम्पर इति शब्दः अस्मिन् सूत्रे केवलं ख प्रत्ययस्य संनियोगेन ख प्रत्ययस्य उपस्थितौ एव उक्तः अस्ति. इत्युक्ते अस्मिन् सूत्रे द्वौ विषयौ एकत्र रूपेण उक्तौ स्तः. एकं ख प्रत्ययः, द्वितीयं परम्पर इति शब्दनिर्माणम्. अनेन प्रकारेण एकस्मिन् सूत्रे यत्र द्वौ विषयौ उक्तौ स्तः तत्र द्वयोः अपि विषययोः एकत्र रूपेणैव प्राप्तिः भवितुम् अर्हति. If a sutra gives two constraints or two components, you cannot isolate one component and just apply it. Parampara iti shabdaha iti ekah amshah, ख इति प्रत्ययः इति अपरः अंशः, उभयोः युगपत् प्राप्तिः भवेत्, नो चेत् उभयोः युगपत् अप्राप्तिः भवेत्. You cannot break a sutram like this and say only one component is acceptable. अतः तत्र अग्रे तेन किं कारणं दीयते? ख प्रत्ययस्य उपस्थितौ एव
परम्परशब्दस्य निर्माणं शक्यं तत्र परम्परा इति शब्दः तस्यां प्रक्रियायां न सिद्ध्यति. Once you have the kha pratyay over there, there is no question of generating parampara. अतः परम्परा इति शब्दः अनेन प्रकारेण नैव सिद्ध्यति. He gives a specific nyaya in this context. He says संनियोग शिष्ट न्यायेन ख प्रत्यय संनियोगः एव परम्परादेश विधानात्. तत्र व्याकरणशास्त्रे संनियोगशिष्टन्यायः इति कश्चन न्यायः वर्तते. संनियोगशिष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः. सेम थिंग दैट आई एक्सप्लेन्ड. संनियोगशिष्टानाम् इत्युक्ते components 2 3 4 that have been told in a single sutram. संनियोगशिष्टानां सह वा प्रवृत्तिः, all of them will appear at the same context. Sahava nivrittihi. If one is not present, none of them will be present. अतः संनियोग विशिष्ट न्यायेन संनियोग विशिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इति न्यायेन ख प्रत्ययः अस्ति चेदेव परम्पर शब्दः, ख प्रत्ययः नास्ति चेत् परम्पर शब्दः अपि न भवति इति सर्वम् उक्त्वा अतः परम्परा इति शब्दः अनेन प्रकारेण नैव सिद्ध्यति. परम्परा इति शब्दः अव्युत्पन्नः ज्ञेयः. It is a word in the language which does not have a vyutpatti. परम्परा इति शब्दः अव्युत्पन्नः ज्ञेयः इति अत्र तेन पक्षः उपस्थापितः अस्ति. अस्मिन्नेव सूत्रे परोवर परम्पर इत्यस्मिन्नेव सूत्रे सिद्धान्तकौमुद्यामपि अयमेव बिन्दुः स्पष्टीक्रियते. परम्परा शब्दः तु अव्युत्पन्नं शब्दान्तरं स्त्रीलिङ्गम्. It's a different word and it has nothing to do with parampara. Parampara शब्दः भिन्नः, अव्युत्पन्नः शब्दान्तरं स्त्रीलिङ्गम्. तस्मात् शय प्रत्यये कृते पारम्पर्य इति शब्दः अमरकोशे यः प्रयुक्तः अस्ति सः दृश्यते इति तत्र भट्टोजी दीक्षितेन अग्रे स्पष्टीकृतमस्ति. अतः इदानीम् एतद् व्याख्यानं पुनरेकवारं क्रमेण पश्यामः. यत्तु मुकुटेन उक्तं पूर्वे च पूर्वतराश्च इति द्वन्द्वे परोवर परम्पर पौत्रपौत्रम् अनुभवति इति निर्देशात् परम्पर आदेशे टापि परम्परा. तदुक्तं विनापि प्रत्ययम् इत्युक्ते विनापि ख प्रत्ययं परम्परा शब्दः दृश्यते. एतत् सर्वं चिन्त्यं क्वेश्चनेबल. संनियोगशिष्टन्यायेन ख प्रत्यय संनियोग ख प्रत्ययस्य उपस्थितिः एव परम्परादेश विधानात्. अतः परम्परा शब्दस्य तु अव्युत्पन्नत्वात्. तदुक्तम् अस्ति हि परम्परा शब्दः अव्युत्पन्नं प्रातिपदिकम्. अतः अत्र कः निर्णयः इति चेत् परम्परा इति शब्दः अव्युत्पन्नं प्रातिपदिकम् अस्ति इति अत्र प्रमुखः पक्षः. बहवः वैयाकरणाः एनं पक्षं स्वीकुर्वन्ति. परम्पर इति शब्दात् परम्परा इति शब्दः नैव सिद्ध्यति इति तेषाम् आशयः. इति स्थिते तत्र कश्चन गौणः सेकेण्डरी गौणः पक्षः अपि अस्ति. अस्मिन् पक्षे परम्पर इति पृथग् रूपेण शब्दः कथञ्चित् सिद्ध्यति. तदनन्तरं तस्मात् टाप् प्रत्यये कृते परम्परा इत्यपि भवितुम् अर्हति इति केचन पण्डिताः मन्यन्ते. सः एव पक्षः अत्र अन्ते दत्तः अस्ति. तस्यैव अग्रे विवरणं शब्दकल्पद्रुमे अपि दीयते. सो इन शब्दकल्पद्रुम परम्परः तथा परम्परा इत्येतयोः उभयोः वर्णनं क्रमेण दत्तमस्ति. तत्र परम्पर अकारान्त वर्ड अयं शब्दः भाषायां पृथग् रूपेण विद्यते. ख प्रत्ययस्य तत्र सन्दर्भः नास्ति, अ सेपरेट वर्ड ऑल टुगेदर इति शब्दकल्पद्रुमे अपि निर्देशः अस्ति. अयं शब्दः कथं
सिद्ध्यति. So now we are talking about the akaranta word. अयं शब्दः कथं सिद्ध्यति इति चेत् परं पिपर्ति. प्रू इति धातुः अस्ति. प्रू टू टेक केयर. परम एक्सटेंसिवली. परम पिपर्ति. अतिशयेन पिपर्ति. The one who takes proper care. इत्यस्मिन् अर्थे परम इति उपपदस्य उपस्थितौ प्रू इति धातोः अच् प्रत्यये कृते परम पर इति शब्दः सिद्ध्यति. तत्र प्रक्रियायां परम इत्यस्य मकारस्य लुकि प्राप्ते तत्पुरुषे कृति बहुलम इति सूत्रेण सह निषिध्यते. So the m remains as it is. Param plus par becomes parampara. So param iti upapadam. Pru plus acha becomes para. So param plus para becomes parampara. Same thing has been told in those last 2-3 lines also. Param piparti pachadyacha. पचादिगणे अयं धातुः अस्ति. नो चेत् पचादिगणस्य आकृतिगणत्वं स्वीक्रियते. अतः अस्मात् धातोः अच् इति प्रत्ययः भवति. परम् इति उपपदस्य उपस्थितो भवति इति सर्वं मत्वा तत्र परं पर इति अकारान्तः शब्दः सिद्ध्यति. तस्य कः अर्थः इति चेत् great grandson and the subsequent generations. So see, the meaning is this, that the great grandson and the subsequent generations, when they do the Shraddha Tarpanadi Karyam, not just the father, but the previous generations are also benefited. So these previous generations are also taken care of. So this grandson, he takes care of whom? Not just the father, but also the previous generations. That's Atishayena Piparti. Takes care extensively, not just of his own father and mother, but also their parents, the entire lineage has been taken care of. Ataha atra great grandson and the subsequent generations अस्मिन् अर्थे परम्पर इति शब्दः सिद्ध्यति. तस्य वैजयन्ती कोशे अपि निर्देशः वर्तते. नप्तारो पौत्रदौहित्रो प्रतिनप्ता प्रपौत्रकः परम्परस्तु तत्पुत्रः तत्पुत्रोऽपि परम्परः. So he says Naptarah, Pautraha and Dauhitraha. Son's son or daughter's son. The second or third generation, that will be called Naptru. Naptarah iti bahuvachanam. The son of that will be Pratinapta. And the son of that, so great grandson or whatever, great great grandson, whatever is English translation of that, that would be called Paramparaha. So Tatputraha Paramparaha, Tatputraha api Paramparaha. So starting from that great grandson or great great grandson and continuing ahead, everybody will be Parampara iti tatra ashayah. सो तत्र मेदिनीकोशे परम्पर इति शब्दस्य अन्ये अपि केचन अर्थाः उक्ताः वर्तन्ते. परम्परो मृगभेदे प्रपौत्रे तनयस्य च परम्परा परिपाट्यां हिंसा संतानयोरपि. So observe this. Parampara word is in completely different meanings. Mrugabhedaha, a type of animal. Prapautraha, so the great great grandson, and so on. परंपरा इति शब्दः तु परिपाटी, द lineage. नो चेत् हिंसा, किलिंग इत्यस्मिन् अर्थे अपि अयं शब्दः प्रयुज्यते. अनेन प्रकारेण परम्पर इति पृथक् शब्दः भिन्ने अर्थे, परम्परा इति पृथक् शब्दः भिन्ने अर्थे, तर्हि परम्पर इत्यस्माद् टाप् प्रत्यये कृते परम्परा शब्दः नैव सम्भवति. These three pratyayas, तेषां प्रयोगः केवलं लिङ्गपरिवर्तनार्थं भवति, तत्र अर्थपरिवर्तनं न भवति. When you convert bala to bala, or say shikshaka to shikshika, or say deva to devi, केवलं लिङ्गपरिवर्तनं कृतमस्ति, अर्थे भेदः न जायते. अतः यत्र परम्पर इति शब्दस्य भिन्नः अर्थः, परम्परा इति शब्दस्य भिन्नः अर्थः, तत्र टाप् प्रत्यये कृते अपि परम्परा शब्दः न सिद्ध्यति.
तथापि कैश्चित् तादृशी व्युत्पत्तिः दीयते कल्पद्रुमे नास्ति। कल्पद्रुमे परम्पर इति पृथक् शब्दः, परम्परा इति पृथक् शब्दः। तत्र परम्परा इति शब्दस्य विवरणे परम्पर इति शब्दात् अयं सिद्ध्यति इति नोच्यते। अतः कल्पद्रुमकारस्य मतेन तु परम्परा इति अव्युत्पन्नः शब्दः इत्येव उचितम्। परन्तु तत्र पूर्वं यथा मया उक्तं सुधाव्याख्यायां केचन पण्डिताः परम्पर इति शब्दम् आदौ स्वीकृत्य तदा टाप् प्रत्यये कृते परम्परा इति तस्मात् साधयन्ति इति कश्चन गौणः पक्षः। मुख्यपक्षस्तु परम्परा इति शब्दः अव्युत्पन्नः, तस्य प्रकृतिप्रत्ययविभागः नैव दातुं शक्यते इत्येव वैयाकरणैः स्वीकृतः अस्ति। अनेन प्रकारेण अस्मिन् पाठे परम्परा इति शब्दं स्वीकृत्य महती शास्त्रचर्चा कृता दृश्यते। अत्रैव भवतां पुस्तके विद्यमानः 25,200तमः पाठः समाप्तः। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 26,200तमः पाठः व्याकरणशास्त्रे विद्यमानस्य द्वित्वस्य विषये विस्तरेण प्रतिपादनं करोति। So this is actually a very interesting topic, and I will be teaching some aspects that are outside the Bhashapaka book, just so that a proper foundation for this Dvitva gets set. तत्र द्वित्वम् इत्युक्ते किम् इति चेत् तत्तु सर्वैः ज्ञायते, द्विर्वचनम् इति अपि वदामः। सो द्विवचनम् इस् डिफरेंट, एकवचनं द्विवचनं बहुवचनं दैट्स डिफरेंट। दिस इज द्विर्वचनम्, द्विर्वचनम् इति वदामः, द्वित्वम् इति वदामः। डबलिंग ऑफ एन एंटिटी, सामान्य रूपेण व्याकरणे कुत्रचित् डबलिंग ऑफ एन एंटिटी कृतं दृश्यते, तद् द्वित्वम्। एतादृशं द्वित्वं कुत्र कुत्र भवति इति चेत् व्याकरणशास्त्रे आहत्य 3 स्थलेषु द्वित्वं कृतं दृश्यते। सर्वप्रथमं धातुरूपनिर्माणसमये, when you are creating a verb form, तत्र कदाचित् द्वित्वं कृतं दृश्यते। दा इति धातोः ददाति इति भवति, गम इति धातोः लिट् लकारे जगाम इति भवति। सो दैट्स इट द्वित्वम्। द्वित्वे कृते अन्यत् कार्यं भवति, अतः ग ग इति न श्रूयते, ज ग इति श्रूयते, परन्तु तत्र द्वित्वम् अस्ति। क्रू धातोः लुङ् लकारे अचीकरत् इति सिद्ध्यति। पुनरेकवारं, द्वित्वे कृते अन्यत् कार्यं भवति। पठ धातोः सन्नन्तं रूपं पिपठिषति, तत्र द्वित्वमस्ति। भू धातोः यङन्तं रूपं बोभूयति, तत्र द्वित्वमस्ति। अनेन प्रकारेण धातोः रूपनिर्माणसमये द्वित्वं सम्भवति। द्वितीयं स्थलं शब्दनिर्माणसमये वर्णस्य द्वित्वं सम्भवति। So in the first case, it is the dhatu that gets replicated. Da is the entire thing that is getting replicated. Patha is the entire thing that is getting replicated. Atra varnasya dvitvam bhavati. Krishna ityatra shakarasya dvitvam sambhavati. Brahma ityatra makarasya dvitvam sambhavati. Vartika ityatra takarasya dvitvam sambhavati. अनेन प्रकारेण शब्द निर्माण समये अपि द्वित्वं भवति. Most of us are already familiar with both these types of dvitvas. The more interesting is the third one, शब्दस्य प्रयोग समये, वाक्ये शब्दस्य यदा प्रयोगः क्रियते तदा शब्दस्य द्वित्वं भवति. रामः पचति पचति इति वक्तुं शक्यते. रामः नित्यं पचति. रामः विना व्यत्ययं पचति, does not take any break, continuously keeps on cooking. रामः पुनः पुनः पचति इति सर्वम् अर्थं दर्शयितुं
रामः पचति पचति इति वक्तुं शक्यते। ध्यायं ध्यायं परं ब्रह्म स्मारं स्मारं गुरोर्गिरः प्रौढमनोरमायाः इदं मङ्गलाचरणमस्ति। पुनः पुनः ब्रह्मणः ध्यानं क्रियते, पुनः पुनः गुरोः स्मरणं क्रियते। So same meaning, repeated action. ध्यायं ध्यायं परं ब्रह्म इत्यत्र नित्यत्वम् अस्ति इति वदामः। नित्यत्वम् means repetition. रामः पचति पचति इत्यत्र नित्यत्वम् अस्ति इति वदामः। Same action being repeated again and again. The third example is slightly different. Gramo grama siddhavanam. Most of you are familiar with this song. Mrudapi cha chandanamasmin deshe gramo grama siddhavanam. Tatra kim asti? Pratyekam gramaha siddhavanam bhavati. Not just one, but first, second, third, fourth, sarvam api gramaha pratyekam gramaha siddhavanam bhavati. Tatra api dvitvam krutam drishyate. So the meaning is slightly different. Ramaha pachati pachati ityatra repeated action iti asti. Nityatvam iti asti. Gramo grama siddhavanam ityatra multiplicity asti. एकः ग्रामः एकवारं सिद्धवनं, द्वितीयः ग्रामः तदनन्तरं, तृतीयः ग्रामः तदनन्तरम्। अनेन प्रकारेण तत्र वीप्सा मल्टिप्लिसिटी दृश्यते। चतुर्थम् उदाहरणमपि तादृशमेव। पुरुषः पुरुषः गच्छति, प्रथमः पुरुषः गच्छति, द्वितीयः पुरुषः गच्छति, तृतीयः पुरुषः गच्छति, क्रमेण मल्टिप्लिसिटी, सर्वेपि पुरुषाः गच्छन्ति, नो चेत् बहवः पुरुषाः गच्छन्ति इति आशयः। अनेन प्रकारेण शब्दस्य अपि द्वित्वं संस्कृते भवितुमर्हति, यत्र पौनः पुन्यं नित्यता रिपीटेड एक्शन इति अर्थः अस्ति, नो चेत् मल्टिप्लिसिटी वीप्सा इति अर्थः अस्ति। एतत् तृतीयं यद् द्वित्वमस्ति, शब्दप्रयोगसमये जायमानं द्वित्वं, तस्मिन् विषये अस्माकं पुस्तके अग्रे विस्तरेण चर्चा कृता वर्तते। अतः इदानीं धातोः द्वित्वस्य विषये, वर्णस्य द्वित्वस्य विषये किमपि न वदामः, केवलं पीठिकारूपेण द्वित्वस्य विषये किञ्चित् अधिकं वक्तुं मया तस्य उल्लेखः कृतः। इदानीम् अग्रे गत्वा शब्दप्रयोगस्य यद् द्वित्वं, शब्दविशिष्टं यद् द्वित्वं, तस्मिन् विषये चिन्तनं कुर्मः। तत्र एते त्रयः द्वित्वविषयाः अष्टाध्याय्यां कुत्र वर्तन्ते इति अपि वदामि। धातोः विशिष्टं द्वित्वं 6.1 षष्ठाध्यायस्य प्रथमे पादे अस्ति। शब्दनिर्माणसमये वर्णस्य द्वित्वं 8.4 द वेरी लास्ट पाद ऑफ अष्टाध्यायी तत्र अस्ति। शब्दप्रयोगसमये यद्द्वित्वं विद्यते तत् 8.1 इत्यस्य प्रारम्भे अस्ति। 8.1. So repeat, 6.1, 8.4 and 8.1. तत्र 8.1 इत्यस्यैव प्रथमं सूत्रं सर्वस्य द्वे. Very simple. Whatever word comes in that context, the entire word gets replicated. Sarvasya dve. Etat dvitva prakaranam 811 sarvasya dve ityasmat arabhya द्वन्द्वं रहस्य मर्यादा वचन इति सूत्र पर्यन्तं प्रचलति. So this set of 15 sutras talks about this third type of dvitvam. अस्मिन् द्वित्व प्रकरणे आहत्य 15 सूत्राणि वर्तन्ते, परन्तु तत्र विद्यमानं सूत्रद्वयं 814 नित्यवीप्सयोः and 8112 प्रकारे गुणवचनस्य इति सूत्रद्वयं युष्माकम् अध्ययनार्थं भाषापाकपुस्तके वर्तते. So these two sutras need to be studied in sankshepa, in very brief, not in details, just the meaning of the sutras and their application. अतः अन्यानि सूत्राणि इदानीं त्यजामः,
केवलम् 814 नित्यवीप्सयोः तथा च 812 प्रकारे गुणवचनस्य इति द्वयोः सूत्रयोः इदानीं किञ्चित् अध्ययनं कुर्मः। तत्र प्रथमं नित्यवीप्सयोः इति सूत्रम्। इदानीं पूर्वस्मिन्नेव पृष्ठे मया तस्य अर्थः अपि उक्तः। नित्यम् इत्युक्ते कंटिन्यूटी, तथा च वीप्सा इत्युक्ते मल्टिप्लिसिटी। अस्मिन् अर्थे शब्दस्य द्वित्वं भवति। So all the examples from the previous slide over here were actually by the nitya vipsayoho sutram. Nityata means continuity. So Ramah pachati pachati ityatra nityata asti. Dhyayam dhyayam param brahma ityatra nityata asti. तथा च वीप्सा मीन्स मल्टिप्लिसिटी। ग्रामः ग्रामः सिद्धवनं, पुरुषः पुरुषः गच्छति। अतः अत्र नित्यवीप्सयोः इति सूत्रस्य कः अर्थः? नित्यं कंटिन्यूटी तथा च वीप्सा मल्टिप्लिसिटी इत्येतयोः अर्थे शब्दस्य द्वित्वं भवति। तानि एव उदाहरणानि पाचकः पाचकः, a person who continuously cooks, पठति पठति, the action of repeatedly studying, स्मृत्वा स्मृत्वा वदति इति त्रीणि उदाहरणानि कंटिन्यूटी नित्यम् इत्यस्य विषये। ग्रामः ग्रामः रमणीयः, मल्टिप्लिसिटी। So a single grama is not continuously becoming ramaniya, multiplicity is there. So ग्रामः ग्रामः रमणीयः, छात्रः छात्रः पठति इति वीप्सायाः उदाहरणानि। एतदेव अस्माकं कृते आवश्यकम्। अतः नित्यवीप्सयोः इति सूत्रेण नित्यं तथा वीप्सा इत्येतयोः अर्थे शब्दस्य द्वित्वं भवति। एतादृशं द्वित्वं कस्य विषये भवति इति चेत् क्रियायाः विषये भवितुमर्हति। पठति पठति, सो एक्शन ऑफ स्टडिंग इज बीइंग रिपीटेड। स्मृत्वा स्मृत्वा, एक्शन ऑफ रिमेम्बरिंग इज रिपीटेड। नोचेत् पदार्थस्य विषये भवति। ग्रामः ग्रामः, छात्रः छात्रः। अनेन प्रकारेण क्रियायाः विषये नोचेत् पदार्थस्य विषये यत्किमपि द्वित्वं भवति तत् नित्यवीप्सयोः इत्यनेन दीयते। द्वितीयं सूत्रं यदस्माभिः पठनीयं प्रकारे गुणवचनस्य 812। अस्य सूत्रस्य कः अर्थः इति चेत् सादृश्यं, similarity but less than the original. So there is something original and then you try to make something that is similar to the original but of a lesser quality. Similar but not original, less quality than that. अस्मिन् अर्थे अपि शब्दस्य द्वित्वं भवति इति तत्र अस्य सूत्रस्य आशयः। Not just that, परन्तु एतादृशं द्वित्वं यदा भवति तदा द्वौ शब्दौ यौ तत्र सिद्ध्यतः तयोः मध्ये कर्मधारय समासः अपि भवति। So this is not a simple द्वित्वम्, it is a द्वित्वं followed by a कर्मधारय समास। तत्र पश्यामः, see this 8-1-12 इति सूत्रमस्ति, तस्मात् पूर्वमेव कर्मधारयवदुत्तरेषु इति सूत्रं वर्तते। So that कर्मधारय context comes in the next सूत्रम्। प्रकारे गुणवचनस्य इति सूत्रेण यदा द्वित्वं भवति तदा तत्र कर्मधारय समास सदृशं कार्यं भवति। इत्युक्ते समासः भवति, समासान्तप्रत्ययः अस्ति चेत् भवति, पुंवद्भावः भवति इति सर्वं समाससदृशं कार्यं भवति। अतः ईषत् पटुः, पटुः इत्युक्ते skilled. So somebody is really skilled and some other person is trying to make a copy of that. Say the teacher is extremely skilled and the student is now trying to become like him. He has not yet reached there. There is still some gap. Ataha ishat patuhu iti vadamaha. So this aspect, similar but less than original, we are not talking this in the negative context. We are not saying that somebody is great and some other person is trying to mimic that greatness but unable to do that. That's not the negative tone. It's basically saying somebody is growing and he has or she has reached a certain stage but not yet there. So ishat patuhu ityatra
पटुः इति शब्दस्य द्वित्वं भवति। पटुः पटुः तत्र अग्रे समाससदृशं कार्यं कृत्वा पटुपटुः इति शब्दः सिद्ध्यति। ईषदपट्वी स्त्रीलिङ्गे ईषदपट्वी इत्यत्र पट्वी पट्वी इति द्वित्वे कृते तत्र पुनरेकवारं समाससदृशं कार्यं भवति। कर्मधारयसमासे पुंवद्भावः भवति, अतः पटुपट्वी। जस्ट लाइक द वे दीर्घा रज्जुः इत्यत्र दीर्घरज्जुः इति भवति, एवमेव पटुपट्वी सो पुंवद्भावः भवति। ईषद् नव इत्यत्र नवं नवं द्वित्वे कृते नवनव। ईषद् दीर्घा इत्यत्र दीर्घदीर्घा पुनरेकवारं पुंवद्भावः भवति। अनेन प्रकारेण अत्र प्रकारे गुणवचनस्य इति सूत्रेण गुणस्य द्वित्वम् उच्यते। पटु इज अ गुण, पट्वी इज अ गुण, नव इज अ गुण, दीर्घ इज अ गुण क्वालिटी। अतः अत्र गुणस्य द्वित्वार्थम् इदं सूत्रं पाठितमस्ति। अनेन प्रकारेण नित्यवीप्सयोः इत्यत्र क्रियायाः द्वित्वं पदार्थस्य द्वित्वं, प्रकारे गुणवचनस्य इत्यत्र गुणस्य द्वित्वम्, एतयोः द्वयोः सूत्रयोः इत्थम् अध्ययनं कृतम्। इदानीम् अस्य पाठस्य विषयः अस्माभिः द्रष्टव्यः। So all this was purely a background. We have not even entered the discussion of the chapter, but this entire background was necessary before we enter the chapter. इदानीम् अत्र पाठे किमुक्तमस्ति इति चेत्, युष्माकं पुस्तके अस्मिन् पाठे साहित्ये द्वित्वं कुत्र दृश्यते तस्य काव्येषु विद्यमानानि कानिचन उदाहरणानि स्वीकृतानि सन्ति। वेरी वेल नोन एग्जांपल्स, मेनी ऑफ यू माइट हैव स्टडीड दीस काव्यस। मंदं मंदं नुदति पवनः इति मेघदूते अस्ति। खिन्न खिन्न शिखरिषु क्षीण क्षीण परिलघु मेघदूते अस्ति। नवं नवं प्रीतिरहो करोति शिशुपालवधे अस्ति। भीत भीत इव शीतमयूखः किरातार्जुनीये अस्ति। एतेषु सर्वेषु अपि स्थलेषु यदि वयं पश्यामः सर्वत्र द्वित्वं कृतं दृश्यते। मन्दं मन्दं, खिन्नः खिन्नः, क्षीणः क्षीणः। एतेषु सर्वेषु वाक्येषु उदाहरणेषु विद्यमानं द्वित्वं केन सूत्रेण सिद्ध्यति इति अत्र प्रश्नः। So the chapter starts by asking this question, अत्र विद्यमानं द्वित्वं केन सूत्रेण सिद्ध्यति इति प्रश्नः। इदानीं पश्यामः, अत्र धातोः द्वित्वं नास्ति, अत्र वर्णस्य द्वित्वं नास्ति, अत्र शब्दस्य द्वित्वम् अस्ति। अतः 8.1 सर्वस्य द्वे इति प्रकरणे अस्माभिः सूत्रम् अन्वेष्टव्यम्। तत्र अस्मिन् प्रकरणे आहत्य 15 सूत्राणि वर्तन्ते। एतेषां सर्वेषां सूत्राणां सम्यक् अध्ययनं कृत्वा एव केन सूत्रेण द्वित्वं भवति इति वक्तुं शक्यते। परन्तु एतेषां सर्वेषां सम्यक् रूपेण अध्ययनम् इदानीं शक्यं नास्ति, तादृशः समयः अपि नास्ति। अतः you have to take some words granted from me. So take it granted that the two sutras that we have discussed right now, 8.1.4 and 8.1.12, these are the only two sutras that can be considered as valid candidates for justifying the dvitva over here. अन्यानि सूत्राणि यानि सन्ति तेषु भिन्नस्य विषयस्य प्रतिपादनं कृतमस्ति. So dvitva has been told, but in a completely different sense. Those sutras are not applicable in the current context. You have to take it granted from me because we don't have time to discuss all the remaining sutras. अतः अत्र एतेषु उदाहरणेषु द्वित्वं कथं भवति इति प्रश्नस्य यदि उत्तरं दातुम् इच्छामः तर्हि नित्यवीप्सयोः इति एकं सूत्रं, प्रकारे गुणवचनस्य इति अपरं सूत्रम् इति द्वयोः सूत्रयोः विषये चिन्तनं करणीयम्. These are the only short listed ones. तर्हि पश्यामः, नित्यवीप्सयोः इति सूत्रं यदि स्वीकुर्मः तत्र नित्यता इति एकः अंशः अस्ति, वीप्सा इति अपरः अंशः अस्ति।
किं नाम नित्यता? नित्यता इत्युक्ते क्रियायाः अविच्छेदः. The action does not stop, it continues. So what were the examples? Ramah pathati pathati, smrutva smrutva namati. So tatra action has been repeated. Kriyayaha avichchedaha does not take a break. Iti atra nityam iti shabdasya ashayah. इदानीम् अत्र कुत्रापि क्रियायाः अविच्छेदः नास्ति. मन्दं मन्दं, मन्द इज नॉट अ क्रिया, खिन्न इज नॉट अ क्रिया, क्षीण नव भीत नन ऑफ दीज आर क्रियाज. अतः अत्र क्रियायाः अविच्छेदः नास्ति. अतः अत्र नित्यता इत्यस्य आधारेण द्वित्वं न संभवति. तर्हि तत्र द्वितीयः अंशः अस्ति वीप्सा. What did we learn about Vipsa? Multiplicity. Gruham gruham gacchati. Balaha balaha pathati. So multiple entities have to be repeated, or multiple entities have to exist over there. Tarhi atra Vipsa asti va? Mandam mandam cannot be considered as two different entities. Navam navam are not different entities. Kshina is not even an entity. So kshina kshina cannot be considered different entities. अतः अत्र विप्सा इति अर्थः अपि न भवितुमर्हति. तदेव अत्र कैयटेन किञ्चित् फॉर्मल शास्त्ररूपेण निर्दिष्टमस्ति. सः वीप्सा इति शब्दस्य व्याख्यां कथं ददाति इति चेत् पृथक् संख्यायुक्तान् इतरेतर योग प्राप्तान् सर्वान् अर्थान्. So पृथक् संख्या is important. First grammar different than second grammar, different than third grammar, and so on. तत्र पृथक्ता भवेत्, तत्र मल्टिप्लिसिटी भवेत्. एते सर्वेपि विषयाः क्रियया गुणेन वा व्याप्नुवन्. सेम एक्शन इज अप्लाइड अक्रॉस देम. प्रथमः ग्रामः रमणीयः, द्वितीयः ग्रामः रमणीयः, तृतीयः ग्रामः रमणीयः. So same guna is applied on all of them. नो चेत् प्रथमः पुरुषः गच्छति, द्वितीयः पुरुषः गच्छति, तृतीयः पुरुषः गच्छति. सेम क्रिया इज अप्लाइड ऑन देम. सो पृथक् संख्यायुक्तान् इतरेतर योग प्राप्तान् सर्वान् अर्थान् क्रियया गुणेन वा व्याप्नुवन् यदा वाक्यं वक्ति तदा द्विर्वचनं तत्र प्रयोक्तुं शक्यते. दैट इज कॉल्ड वीप्सा. Now here, just like the way we can show one Purusha separate from another Purusha, it is not possible to show one Manda separate from another Manda, or one Khinna separate from another Khinna. अतः अत्र विप्सायामपि द्विर्वचनं न सम्भवति. अनेन प्रकारेण अत्र नित्यवीप्सयोः इति सूत्रेण द्विर्वचनं न सम्भवति. तर्हि तत्र द्वितीयं सूत्रं प्रकारे गुणवचनस्य इति सूत्रेण द्वित्वं सम्भवति वा इति चेत् प्रकारे गुणवचनस्य इत्यत्र तु कर्मधारय समासवत् कार्यं भवति. डू यू सी अ कर्मधारय समास ओवर हियर? नो, दे आर डिफरेंट वर्ड्स. मंदम मंदम, खिन्नः खिन्नः, क्षीणः क्षीणः, नवम नवम. अत्र कुत्रापि समासः नास्ति. भीत भीत इत्यत्र इव इति शब्देनैव तत्र सादृश्यं निर्दिश्यते. सो रिमेंबर, in the prakare gunavachanasya we were talking about dvitva for sadrishya. सादृश्यार्थे द्वित्वम् इति अस्माभिः उक्तम्. अत्र भीत भीत इत्यस्मिन् उदाहरणे इव इति शब्देन एव सादृश्यं दर्श्यते. So शीतमयुख and भीत भीत, that sadrishyam is shown by iva. So then dvitva cannot be used for sadrishya. Same, I mean, you cannot use two tools for doing one and the same thing. So इव इत्यनेन तत्र सादृश्यं निर्दिष्टमस्ति. अतः भीत भीत इत्यत्र द्वित्वं सादृश्यार्थं नास्ति. अतः तत्र प्रकारे गुणवचनस्य इति सूत्रस्य प्रयोगः न सम्भवति. अतः अत्र अस्य सर्वस्य कः आशयः इति चेत् एतेषु सर्वेषु उदाहरणेषु विद्यमानं द्वित्वं नित्यवीप्सयोः इति सूत्रेण न सिद्ध्यति, प्रकारे गुणवचनस्य इति सूत्रेण न सिद्ध्यति, and the remaining 13 sutras are completely different context. Take my words for it. तैः अपि न सम्भवति. तर्हि अत्र एतेषु उदाहरणेषु द्वित्वं कथम् इति तत्र प्रश्नः. अस्य प्रश्नस्य इदानीम् उत्तरं पश्यामः.
अस्मिन् संदर्भे प्रकारे गुणवचनस्य इत्यत्र तत्त्वबोधिन्यां कथं भीत भीत इव शीतमयूखः, कथं खिन्नः खिन्नः शिखरिषु क्षीणः क्षीणः परिलघुपयः, कथं मन्दं मन्दं नुदति इति सर्वाणि एव एतानि उदाहरणानि स्वीकृत्य तेषां स्पष्टीकरणं कथञ्चित् दत्तमस्ति. So Tatvabodhini takes exactly these examples which we discussed and they will try to somehow give a justification. तत्र अस्य व्याख्यानस्य अध्ययनात् पूर्वम् एकं विषयं वदामि. What is the gist of all this? अस्य सर्वस्य सारः कः इति चेत् अत्र अन्तिमा पङ्क्तिः सिद्धस्य गतिः चिन्तनीया. We are going to do some kind of hand waving. We are going to do some kind of twisting of the sutras. We are going to do some kind of tricky business and we will somehow justify the Dvitvam. These techniques are reserved only when Shishtas do this kind of work and we have to justify it. Sthitasya gatihi chintaniya. Atah adu eva vadami. Whatever I am going to teach right now are not simple straightforward techniques. Some twisting is going to happen. Pashyamaha. कथं भीत भीत इव शीतमयूखः, तत्र भीत भीत इत्यत्र द्वित्वं कथम्, इव शब्देन एव सादृश्यस्य विधानं कृतमस्ति, तर्हि पुनः तदर्थं द्वित्वं न आवश्यकम् इति पूर्वपक्षः. सत्यम्, आर्ग्युमेंट इज एक्सेप्टेड. तस्य किम् उत्तरं, भीतेभ्यः भीतः इति कथञ्चित् व्याख्येयम्. That kathanchit word gives out everything, that this is basically hand waving. भीतेभ्यः भीतः इति कथञ्चित् वक्तव्यम्, अतिभीतः इति तत्र आशयः. अतः भीतः भीतः इत्यत्र द्वित्वमेव नास्ति, तत्र पृथक् रूपेण भीत इति शब्दद्वयं वर्तते. So one भीत is different, other भीत is different. A simple samasa has been done. भीतेभ्यः भीतः भीतभीतः इति तत्र तत्त्वबोधिन्यां स्पष्टीकरणं दत्तमस्ति. अतः अत्र इव शब्देन इव सादृश्यस्य निर्देशे कृते द्वित्वं कथम् इति प्रश्ने कृते सत्यम्, अत्र द्वित्वं नास्ति एव, तत्र समासः कृतः भीतेभ्यः भीतः इति आशयः. तेन अतिभीतः इति फलितम् इति तत्र तेन स्पष्टीक्रियते. इदानीम् अस्मिन्नेव सन्दर्भे दुर्घटवृत्तिकारेण, so I have दुर्घटवृत्ति on the next screen, he has given a different explanation. So तत्र दुर्घटवृत्तिकारेण किमुच्यते, कथं भीत भीत इव शीतमयूख इति प्रयोगः. पूर्वपक्षः सः एव, इव शब्देन सादृश्यस्य उक्तत्वाद् द्वित्वमेव न सम्भवति. तर्हि किमुच्यते, आधिक्ये द्वे भवतः इति वार्तिकेन द्वित्वं भवति. So he quotes a certain vartika called adhikye dve bhavatah. When something has to be shown in extreme quantity, तत्र द्वित्वं सम्भवति इति किञ्चित् वार्तिकं तेन तत्र स्थापितम् अस्ति. सो सः किं वदति, आधिक्ये द्वे भवतः इति वार्तिकम् अस्ति. So this is not नित्यवीप्सयोः, this is not प्रकारे गुणवचनस्य, but this is आधिक्ये द्वे भवतः इति तत्र वार्तिकम् अस्ति. भीतत्वात् आधिक्यम्, even beyond the feeling of being afraid, that is being told by the द्वित्व. यथा दर्शनीय दर्शनीयाद्य रोचते इत्यत्र दर्शनीयतायाः आधिक्यम्. So something is darshaniya and beyond darshaniya or extreme darshaniya इत्यस्मिन् अर्थे यथा अत्र द्विर्वचनं कृतमस्ति, तथैव भीत भीत इत्यत्रापि द्विर्वचनं कृतमस्ति. अतः दुर्घटवृत्तिकारेण आधिक्ये द्वे भवता इति किञ्चित् वार्तिकं स्वीकृतमस्ति. तत्त्वबोधिनीकारेण तु तत्र भीतेभ्यः भीतः इति समासस्य विधानं कृतमस्ति. नाट् जस्ट् दैट, परन्तु तत्र अग्रे दुर्घटवृत्तिकारस्य चिन्तनम् अनुचितमस्ति इति अपि तत्त्वबोधिन्यां स्पष्टीक्रियते. अतः तत्त्वबोधिनीकारः स्वस्य पक्षम् आदौ उपस्थापयति, तदनन्तरं सः किं वदति, आधिक्ये द्वे वाच्ये इति वार्तिकेन
भीत भीतादौ द्वित्वम् इत्यस्मिन् अर्थे दुर्घटवृत्तिकारेण यत्किमपि उक्तं समाधानं नादर्तव्यम्, not acceptable. किमर्थं नादर्तव्यम्? तादृशस्य वार्तिकस्य अप्रसिद्धत्वात्. That Vartika, whatever Durgata Vrittikara says, Adhikye Dve Vache, where is it? It's not there in Ashtadhyayi. It's not there in Mahabhashya. You don't see the reference of this Vartika in Paninian grammar. Even if you see it, it's in some manuscripts, not everywhere. Ataha, atra Adhikye Dve Vache iti Vartikam भाष्यकारेण स्वीकृतं नास्ति इति कारणात् तद्नैव स्वीकर्तव्यं, तस्य औचित्यं नैव मन्तव्यम्। अतः दुर्घटवृत्तिकारस्य स्पष्टीकरणम् अनुचितमस्ति इति तत्र तत्त्वबोधिनीकारस्य आशयः। अतः तेन स्वस्य भिन्नं स्पष्टीकरणं दत्तमस्ति। पुनरेकवारं पठामि। कथं भीत भीत इव शीतमयूखः इति भारविः इव शब्देन सादृश्यस्य उक्ततया इह प्रकारे द्वित्व अयोगात् सत्यं भीतेभ्यः भीतः इति कथञ्चित् व्याख्येयं तेन अतिभीतः इति फलितम्। आधिक्ये द्वे वाच्ये इति वार्तिकेन भीत भीतादौ द्वित्वम् इति दुर्घटादिभिः उक्तं समाधानं नादर्तव्यं, तादृशस्य वार्तिकस्य अप्रसिद्धत्वात् इति सर्वं भीत भीत इव शीतमयूख इति प्रयोगस्य स्पष्टीकरणम्। तदनन्तरम् अग्रे द्वितीयः प्रयोगः। खिन्न खिन्न शिखरिषु पदं यस्य गन्तासि यत्र क्षीण क्षीण परिलघुपयः स्रोतसां चोपयुज्य इति मेघदूते खिन्नः खिन्नः इति अस्ति, क्षीणः क्षीण इति अस्ति। अत्र कथं द्वित्वं? वीप्सा तु अत्र न संभवति. What is vipsa? Multiplicity. That is not possible. So he gives the purva paksha. पदार्थस्य अभेदस्य अभावेन वीप्सार्थस्य असंभवः. वीप्सा is not possible. तर्हि किं स्पष्टीकरणम्? He says you artificially impose levels of khinnata. Little khinna, more khinna, even more khinna. Little kshina, even further kshina, even more than that. Anena prakarena, if you impose artificial levels, then somehow multiplicity can be accepted. Ataha एकस्य अपि खेदावस्थासु क्षयावस्थासु च भेदं परिकल्प्य वीप्सा बुद्ध्या कथंचित् तत्र भेदः स्वीकर्तव्यः. As I said, it's a little bit hand waving beyond a point. कथंचित् तत्र वीप्सा स्वीकर्तव्यः, भेदः स्वीकर्तव्यः, तर्हि वीप्सा इति स्वीकृत्य द्विर्वचनं संभवति. तदनन्तरम् अग्रे तृतीयम् उदाहरणं कथं मन्दं मन्दं नुदति पवनः. So the wind goes slowly or swiftly, softly, whatever. So mandam mandam nudati pavanah ityatra katham atra mandam mandam ityasa spashtikaranam datavyam iti cheta. He first put forth the purva paksha. Vipsa iti nasti. Vipsarthasya asambhavad. अनेनैव द्विर्वचने कृते, अनेनैव इत्युक्ते प्रकारे गुणवचनस्य इति यदि द्विर्वचनं कुर्मः तर्हि तत्र कर्मधारयसमासः भवेत्. तादृशे कर्मधारयसमासे कृते अवश्यं प्रयोगः दृश्यते. सो मंद मंद मुदित is a prayoga that you see. So if you see a prayoga called manda manda mudita, that is a valid prayoga by prakare gunavachanasya. किमर्थं? तत्र कर्मधारयसमासः कृतः अस्ति. परन्तु अत्र मन्दं मन्दम् इत्यत्र कर्मधारयसमासः नास्ति. अतः अत्र प्रकारे गुणवचनस्य इति सूत्रेण अपि द्वित्वं न संभवति, विप्सया अपि द्वित्वं न संभवति, नित्यत्वेन अपि द्वित्वं न संभवति इति सर्वं पूर्वपक्षः इति चेत् सत्यम्. All this is acceptable, and the way he resolves this is very beautiful. He says the two mandas are completely irrelevant. First manda is about the cloud. The megha is going slowly. The second manda is about the wind. The wind is moving slowly. So those of you who have studied Meghaduta will appreciate what I'm talking right now.
For others, it's probably just yet another explanation. Parantu tatra meghaha mandam gacchati, pavanaha api mandam gacchati, इति द्वौ अपि मन्दशब्दौ भिन्नयोः पदार्थयोः सह स्वीकर्तव्यौ इति तत्र आशयः. स्वतः मन्दगामिनं त्वाम् इत्युक्ते त्वां मेघं पवनः मन्दं नुदति इति कथञ्चित् व्याख्येयम् सिद्धस्य गतेः चिन्तनीयत्वात्. अनेन प्रकारेण त्रयाणाम् उदाहरणानां विषये भिन्नैः भिन्नैः प्रकारैः अत्र तत्त्वबोधिनीकारेण कथञ्चित् द्वित्वस्य स्पष्टीकरणं दत्तमस्ति. दुर्घटवृत्तौ अपि आधिक्ये द्वे भवतः इति भीतभीत इत्यस्य अस्माभिः चिन्तनं दृष्टं. नवं नवं प्रीतिरहो करोति इत्यत्र कथं तस्य समर्थनं करणीयम् इति चेत्, सो अनदर नवं नवम् इति प्रयोगः माघेन कृतः अस्ति. तत्रापि कर्मधारयसमासः करणीयः चेत् नव नव इति भवेत्. परन्तु नवं नवम् इति कथमस्ति इति चेत् he gives his own technique. He says akara prashleshah drashtavyaha. He says there is an extra a. So this is not navam navam, this is a navam navam, and a has been somehow forgotten. So let's add it. A navam navam. A navam navam ityukte kim? Something that is not actually new is also made new. So akara prashleshah atra drashtavyaha. प्रीतिहि अनवम नवम tanoti. Love makes even the old things appear new. Very beautiful Prashlesha explanation. And he says that is the reason aho. Aho means oh, exclamation. Aho is used in this shloka. Navam navam प्रीतिहि aho karoti. किमर्थम अहो इति शब्दः प्रयुक्तः अस्ति? अनवं नवं करोति इति आशयः. अतः तत्र अकारप्रश्लेषः द्रष्टव्यः. प्रीतिः अनवं चिरन्तनम् अपि नवं तनोति इति आश्चर्यम् इति तत्र तेन स्पष्टीक्रियते. तदनन्तरम् अन्तिमम् उदाहरणं मन्दं मन्दं नुदति पवनः इत्यत्र मन्दं मन्दम् इति द्वित्वं कथं कृतम् इति चेत्, he says, now this is actually extremely weird to understand and explain, but I will try. He says that in this dvitva prakaranam, amredita is a special term that has been defined by Panini. Yada dvitvam bhavati, so x becomes x and x repeated. Tatra dvitiyaha yaha shabdaha tasya amredita iti kachit samnya bhavati. Amredita is a technical term which is given to the second of the two repeated entities. एतदुक्त्वा तत्र दुर्घटवृत्तिकारेण अयं प्रश्नः क्रियते. आम्रेडित इति शब्दः किमर्थं वक्तव्यः? Why does Panini have to create a huge word called amredita? He could have created a simple word like ga, gha, pa, pha. Because he has created such small terms, ghu iti asti, gha iti asti, ghi iti asti. अनेन प्रकारेण लघुसंज्ञाः पाणिनिना प्रयुक्ताः सन्ति. तर्हि अत्र आम्रेडित इति बृहती संज्ञा किमर्थम्? तर्हि आम्रेडित इति शब्दस्य भाषायां रिपिटिशन इति अर्थः अस्ति. तादृशं रिपिटिशन, तादृशं पौनःपुन्यं, तादृशं द्वित्वं कुत्रचित् भवितुं शक्नोति इति ज्ञापयितुं पाणिनिना आम्रेडित इति महान् शब्दः इति दीर्घः शब्दः प्रयुक्तः अस्ति इति अत्र दुर्घटवृत्तिकारस्य मतम्. So instead of using a simple term like ka, kha, ga, whatever, why does Panini use a huge term called amredita, which actually has a real meaning in the language? And the answer is that Panini wants to exploit that meaning. Panini wants to use that meaning. He wants to piggyback on that meaning in the sutras also. So kutrachit repetition icchate chit vitvam bhavati. Kathanchit there is a repetition of manda. So we have to accept a dvivachana is what he says. Ataha tasya paramamreditam iti mahasamnya karanena atra dvitvam kalpaniyam. अनेन प्रकारेण कथञ्चित् आम्रेडित संज्ञायाः आधारेण तेन अत्र द्वित्वं निर्दिष्टमस्ति.
अत्र अकारप्रश्लेषस्य यः विषयः मया उक्तः सः एव विषयः मल्लिनाथेन अपि स्वस्य व्याख्याने निर्दिष्टः अस्ति। अतः अयं विषयः बहुभिः वैयाकरणैः स्वीक्रियते, परन्तु आधिक्ये द्वे भवतः इति विषयः, नो चेत् महासंज्ञाकरणम् इति विषयः, एतत्तु सर्वं दुर्घटवृत्तिकारस्यैव मतम्। अस्य अग्रे अन्यैः वैयाकरणैः कुत्रापि ग्रहणं कृतं नास्ति। अनेन प्रकारेण अत्र अस्मिन् पाठे शब्दस्य द्वित्वं, तस्य सूत्रद्वयं, तथा च साहित्ये मुख्यरूपेण मेघदूते, अन्यत्रापि शिशुपालवधे, किरातार्जुनीये यत्किमपि साहित्ये द्वित्वं वर्तते तस्य कथं स्पष्टीकरणं दातुं शक्यते इत्यस्मिन् विषये महान् शास्त्रविषयः उपस्थापितः अस्ति। अत्रैव भवतां पुस्तके विद्यमानः षड्विंशत्यधिकद्विशततमः पाठः समाप्तः।